येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। सुप्रभातं भवतां सर्वेषां स्वागतं। भवन्तः अत्यन्तं परिश्रमं कुर्वन्तः सन्ति, पुनश्च महतां विदुषां दर्शनमपि कुर्वाणाः भवन्तः वर्तन्ते। नैके विद्वांसः अत्र समागत्य भवतः सर्वान् अपाठयन्। येषां क्रमः अस्ति ते आगत्य अस्मान् सर्वान् पाठयन्तः सन्ति। तस्मिन् पाठ्यक्रमे इत्युक्ते तस्य पाठनस्य क्रमे अद्य अस्माकं मध्ये अस्माकं वर्गं प्रति ये समायाताः सन्ति आचार्याः प्रियव्रत मिश्र महोदयाः, इमे वस्तुतः शृङ्गगिरौ अध्ययनम् अकुर्वन् अनन्तरम् आदर्श महाविद्यालये अध्यापनम् अकुर्वन् साम्प्रतम् एते आचार्याः जगन्नाथ संस्कृत विश्वविद्यालय पुर्यां सहाचार्यरूपेण कार्यं कुर्वाणाः सन्ति। भवन्तः महान्तः वैयाकरणाः सन्ति, नैकेषु शास्त्रेषु प्रावीण्यम् आदधानाः सन्ति। एतेषाम् इतोपि एकं वैशिष्ट्यमस्ति, एते शास्त्रयुक्तान् श्लोकान् रचयन्ति, अथ च तत्र श्लोकानाम् आङ्ग्लानुवादमपि स्वयमेव कुर्वन्तः भवन्ति। बहुधा अस्माभिः लोके नैके अपशब्दाः श्रूयन्ते, तेषां शब्दानां साधुत्वं कथम् अस्ति व्याकरणदृष्ट्या, तादृशान् शब्दान् अपि एते शुद्धीकुर्वन्तः सर्वदा भवन्ति। अतः एतादृशान् आचार्यान् वयं सम्प्राप्य अत्यन्तं नितरां मोदामहे। एते प्राचीनाः सन् अपि आधुनिके जगति यानि कार्याणि भवन्ति, संस्कृत दृष्ट्या यानि कार्याणि साधूनि सन्ति तानि कार्याणि सम्पादयन्तः वर्तन्ते। बहुधा तत्र लिखन्तः भवन्ति, शब्दान् प्रतिपादयन्तः भवन्ति, शब्दानां व्युत्पत्तिम् एते लिखन्तः भवन्ति। एतादृशाः आचार्याः सन्ति। एतेषाम् आचार्याणां वयम् अस्माकं परिसरे हार्दं स्वागतम् अभिनन्दनं च व्याहरामः। आचार्याणाम् औपचारिकं स्वागतीकर्तुम् अहम् अस्माकं वर्गसंयोजकान् पुनश्च सुभाष महोदयान् सादरं प्रार्थये। मालया स्यूतप्रदानेन सम्मानवस्त्रप्रदानेन च एतेषां स्वागतं कुर्वन्ति। पुनः स्वागत गुरुजी। अयं ग्रन्थः वस्तुतः प्रथमे दिने एव अपेक्षते स्म, किन्तु कारणान्तरैः अयं ग्रन्थः ह्यः एव प्राप्तः अस्ति। अतः इमं ग्रन्थमपि वयम् आचार्येभ्यः प्रदद्मः। इदानीम् औपचारिकं स्वागतवचनं कथयितुम् अस्माकम् आचार्यान् प्रार्थये। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। सम्माननीयाः अस्माकम् अनुजाः अथ च संस्कृत जगति सुप्रतिष्ठिताः आचार्याः
अनुजाः डॉक्टर प्रियव्रत मिश्र महोदयाः अथ च अस्माकं विद्याशाखायाः डॉक्टर सुभाष चंद्र मीणा महोदयाः तथैव वर्गं सञ्चालयन्तः सुसञ्चालयन्तः सन्ति अस्माकं विद्याशाखायाः रत्नभूताः विद्वांसः विनीताः श्रीमन्तः नरेश सिंह महोदयाः अथ च समेऽपि प्रयांसः छात्राः। भवन्तः जानन्ति एव इदानीमपि सवर्गः प्रचाल्यमानः वर्तते। तत्र अद्य ये अध्यापयितुं समागताः सन्ति ते विशिष्टान् गुणान् धारयन्तः वर्तन्ते, विशिष्टान् गुणान् धारयन्ति। एतेषां पार्श्वे केचन भवन्ति केवलं वैयाकरणाः। अस्माकम् उदाहरणमपि अस्ति केवलवैयाकरणः। केवलवैयाकरणः इति यद् उदाहरणमस्ति तेन किमपि व्यज्यते। यथा मादृशाः अहमस्मि केवलवैयाकरणः, अत्र तावत् केवलवैयाकरण इत्यनेन किञ्चित् व्यज्यते, तथा तावत् तस्य सम्माननं संस्कृतजगति न भवति। किन्तु एते मिश्रवर्याः अस्माकम् अनुजाः प्रियव्रत मिश्र महोदयाः तादृशाः विद्वांसः सन्ति यत् एतेषां पार्श्वे केवल वैयाकरणत्वं नास्ति। एते महान्तः वैयाकरणाः सन्ति। साहित्यशास्त्रे अपि एतेषां महान् श्रमः विद्यते। ह्यः एव तावत् रात्रौ छन्दो विषये तावत् एते उपस्थापितवन्तः, तथा चिन्तनम् एतेषां वर्तते। केचन भवन्ति येषां पार्श्वे ज्ञानं भवति, अध्ययनं वर्तते, किन्तु अनुभवः नास्ति। विद्या तावत् चतुर्विधा उपयुक्ता भवति, आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन। एतेषां अस्माकम् अनुजानां पार्श्वे मिश्रमहोदयानां पार्श्वे व्यवहारकाले विद्या वर्तते, व्यवहारकालिकी विद्या वर्तते। आगमकालः अपि स्वीकृतः अस्ति, स्वाध्यायकालोऽपि एतेषां जातः, प्रवचनकालः कुर्वन्तः सन्ति। बहुभ्यः दिनेभ्यः बहुभ्यः वर्षेभ्यः अध्यापयन्तः अपि सन्ति। प्रवचनकालोऽपि विद्यते, तथा च व्यवहारेपि विद्या वर्तते। विद्या ददाति विनयं, विनयशीलतां दृष्ट्वा विद्यायाः कार्यमस्ति विनयः। अतः विनयं दृष्ट्वा एतेषां विनयः विद्यते, कार्यं दृष्ट्वा कारणम् अनुमीयते। अतः एतेषां पार्श्वे यद्यपि वयं जानीमः, तथापि विद्यायाः यत् फलमस्ति, विनयरूपं यत् फलमस्ति, तत् फलमपि एतेषां पार्श्वे विद्यते। तादृशाः अनुजाः एते वर्तन्ते अस्माकं। ततः तादृशान् विदुषः प्राप्य वयं सर्वे धन्याः। अस्माकं परिसरोऽपि धन्यः, वयमपि अस्माकं विद्याशाखापि धन्या वर्तते। अतः साक्षादेव एतेषाम् अधिकम् अनुक्त्वा एतेषां परिसरपक्षतः अस्माकं कुलपति महोदयाः, यतोहि एते सर्वेपि विद्वांसः चिताः सन्ति, अतः अस्माकं कुलपति विश्वविद्यालयस्य कुलपतिपक्षतः, अस्माकं निदेशकपक्षतः, अस्माकं विद्याशाखापक्षतः, अहं वर्गसंयोजकपक्षतः, अस्माकम् अखिल भारतस्तरे संयोजकाः सन्ति आचार्य कुलदीप शर्माणः, तत्पक्षतश्च एतेषां हार्दिकम् अभिनन्दनं तावत् विनिवेद्य इदानीं साक्षादेव एतेषां पार्श्वे गच्छामि यत् एते साक्षादेव भवतः सर्वान् पाठयन्तु। इदानीम् आचार्याः अस्माकम् अनुजाः महान्तः विद्वांसः डॉक्टर प्रियव्रत मिश्र महोदयाः, एते जगन्नाथ विश्वविद्यालये एसोसिएट पदे सहाचार्य पदे वर्तन्ते। एतेषां बहु श्रमः विद्यते। इदानीं यदा पाठयिष्यन्ति तथा तावत् एतेषाम् अध्यापनेन स्वतः एव भवन्तः अनुमातुं शक्नुवन्ति। अतः साक्षादेव इदानीं भवतां पार्श्वे गच्छामि। इदानीं पाठयन्तु, कृतार्थी कुर्वन्तु अस्मान् सर्वान्।
नमः पाणिनिकात्यायन पतंजलिभ्यः, नमः शब्दविद्या संप्रदायकर्तृभ्यः, नमो महद्भ्यः, नमो आचार्येभ्यः, नमो गुरुभ्यः। कलयतु कुशलं नः कोऽपि कारुण्यराशिः, समाहारः साम्नां प्रतिपदं ऋचां धाम यजुषां, लयः प्रत्यूहानां लहरिविततेर्बोधजलधे, कथादर्पक्षिभ्यः कथककुलकोलाहलभवं, हरत्वन्तर्ध्वान्तं हयवदन एषा हलहल। कृच्छ्रगहनयोः कषः इति सूत्रे निष्ठायाम् अनिट् विधातुमिदं सूत्रं प्रवृत्तं। तत्र दीक्षितः कष्टं शास्त्रम् इति उदाहरति। कष्टम् इति पदस्य शास्त्रम् इत्यनेन उदाहरणपुरस्सरं शास्त्रं कष्टम् इति उदाहरति। नूनम् अस्य अध्ययने वयं कष्टं नूनम् अनुभवाम एव, तथापि अध्ययनात् परं यत् ज्ञानम् अस्माभिः लभ्यते तेन सुखमेव जायते। तादृशस्य कष्टभूतस्य शास्त्रस्य संसाधनं नैकैः महर्षिः, नैकैः आचार्यैः, महर्षिभिः आचार्यैः तादृशानि शास्त्राणि विरचितानि सन्ति। तत्तादृशानां शास्त्राणां साम्प्रतमपि प्रचारः प्रसारः भवतु, जनाः शास्त्रज्ञाः भवन्तु, अस्मच्छात्राः प्रवीणाः भवन्तु इति मनसि निधाय योऽयं प्रकल्पः महद्भिः आचार्यैः, संस्कृतकुलस्य कुलपतिभिः आचार्यैः, तर्ककर्कशन्यायशास्त्रप्रवीणैः आचार्यैः हृदयेन सर्वदा स्मेराननाः वर्तन्ते अस्माकं कुलपतयः प्रोफेसर् श्रीनिवास वर्खिडिवर्याः। तत्तादृशेभ्यः आचार्येभ्यः ऐदं प्राथम्येन नमो वाकं प्रशास्य अस्य शास्त्रप्रशिक्षणवर्गस्य स्वरूपनिर्धारणे ये तावत् सन्ति नैकशास्त्रनिधिष्णाः विद्वन्मचर्चिकाः आचार्याः के देवनाथवर्याः, प्रोफेसर् ब्रजभूषण ओझावर्याः, अन्ये च गुरुदेशीयाः विद्वांसः तत्समेभ्योऽपि समानतन्त्रेण नमो वाकं प्रशास्य एतादृश शास्त्रप्रशिक्षणवर्गः, विशेषतः व्याकरणस्य प्रशिक्षणवर्गः कुत्र भवति इत्युक्ते सर्वादौ जयपुरपरिसरः एव मनसि आयाति। यतोहि अस्य परिसरस्य व्याकरणपरम्परा सुमहती वर्तते। यत्र एतादृशाः आचार्याः भवन्ति, नूनम् एषः परिसरः योग्यः इति मन्वानाः सफलसञ्चालकेभ्यः, परिसरस्यास्य निदेशकवर्येभ्यः, प्राच्य अर्वाचीनविद्यापारङ्गतेभ्यः, स्मेराननेभ्यः आचार्येभ्यः, प्रोफेसर् सुरेश शर्मा महाभागेभ्यश्च नतिततीः समर्प्य शास्त्रोदधौ सन्तरणकुशलेभ्यः, सहजस्वभावेभ्यः, पीतपातञ्जलजलेभ्यः आचार्येभ्यः, अस्मत् ज्येष्ठेभ्यः आचार्येभ्यः, प्रोफेसर् विष्णुकान्त शर्मा महाभागेभ्यः, प्रशिक्षणवर्गस्यास्य संयोजकवर्येभ्यः मनसा हृदयेन सश्रद्धं प्रणामाञ्जलिं विज्ञापयन्, तत्सहयोगिभ्यः शब्दविद्यायां कृतश्रमेभ्यः आचार्येभ्यः, अस्मदनुजेभ्यः, नरेशसिंहवर्येभ्यः, सुभाषवर्येभ्यः, अन्येभ्यः सहयोगिभ्यः समेभ्योऽपि एकतन्त्रेण नमो वाकं प्रशास्य शास्त्रम् अधिजिगान् समानेभ्यः भवद्भ्यः छात्रेभ्यः शुभकामनया आप्लावितः सन् साम्प्रतं प्रकृतं किञ्चिदत्र शास्त्रमनुसरामः। प्रौढमनोरमायाः अजन्तभागः अस्मिन्
शास्त्रप्रशिक्षणवर्गे अत्र प्रकल्पितो वर्तते। तत्र अजन्तभागे पुल्लिङ्गे तावत् आदौ अकारान्तशब्दस्य प्रतिपादनानन्तरम् आकारान्तशब्दस्य प्रतिपादनानन्तरं यदा ह्रस्वैकारान्तशब्दः आगतः तदा हरिशब्दः आदौ आगतः। प्रसङ्गवशात् तत्र शेषोऽख्यसखी इति सूत्रम् उपन्यस्तं, यतोहि ह्रस्वैकारान्तशब्दस्य तत्र घिसंज्ञा विधीयते। अतः प्रसङ्गवशात् शेषोऽख्यसखी इत्यत्र असखी इति पदम् उपन्यस्तं। सखी शब्दं वर्ज्यम्, इकारान्तोकारान्तशब्दानां घिसंज्ञा विधीयते तेन। तत्र असखी इति यत् पदमागतं तस्य घिसंज्ञा न भवति खलु, तर्हि का गतिः तस्य शब्दस्य इति विचिकित्सायां सखिशब्दं प्रतिपादयन् सखिशब्दस्य रूपाणि तर्हि कथं भवन्ति, यदि घिसंज्ञकं पदं तन्न स शब्दः न घिसंज्ञकः तर्हि कथं तस्य रूपाणि भवन्ति इति मनसि निधाय सखिशब्दविषये अत्र उपन्यसति ग्रन्थकारः अनङ्सौ इति सखिशब्दात् परं सुविभक्तौ इदं सूत्रम् आगच्छति अनङ्सौ इति। कौमुद्यां भवद्भिः अधीतं स्यात्। अनङ्सौ इति द्विपदात्मकमिदं सूत्रं। पूर्वसूत्रात् सख्युरसम्बुद्धौ इति सूत्रात् सम्पूर्णं सूत्रमेव अनुवर्तते। सर्वनामस्थाने इति पदमपि सर्वनामस्थाने च असम्बुद्धौ इत्यतः सर्वनामस्थाने इति अनुवर्तते। इत्थं च सख्युरङ्गस्य अनङ् स्यात् असम्बुद्धौ सौपरे इति अर्थः प्रतिपादितैः तत्र तावत् कौमुद्याम्। अनङ्सौ इति अनङ् इति आदेशः यद्यपि अनेकालादेशः तथापि अयम् आदेशः ङिदादेशः, अतः ङिच्च इति परिभाषया अन्त्यस्य स्थाने भवति। एवं च सखिरङ्गस्य अन्त्यः वर्णः इकारः, तस्थाने इकारस्थाने अनङादेशे अनुबन्धलोपे च सखन् प्लस् सु इत्यवस्थायां सर्वनामस्थाने चासम्बुद्धौ इत्यनेन उपधायाः दीर्घे ततः हल्ङ्याप्यदीर्घः सुतिस्य प्रक्तं हल् इत्यनेन सुलोपे नकारस्य पुनः नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपे च सखा इति पदं जायते। इति एतावता कौमुदीग्रन्थः तत्र उपन्यस्तः। इदानीं मनोरमायां तावत् दीक्षितः अस्य विषये किञ्चित् भिन्नतया प्रतिपादयति। ननु अनङ्सौ इति सूत्रं किमर्थं? सोर् डा इत्येव किञ्चित् मूलं पश्यन्तु। सोर् डा इति सूत्रं भवतु। सखा इति खलु पदं साधनीयम् अस्माभिः। सोर् डा इति सूत्रं भवतु, अर्थात् सुस्थाने डा आदेशः भवतु। डा आदेशः डकारः आदौ अस्ति इति कृत्वा लषक्वदर्धित इत्यनेन ड इत्यस्य इत्संज्ञा लोपश्च। एवं च आकारः चुटु इत्यनेन ड इत्यस्य लोपः। एवं च इदानीं डित् अयं प्रत्ययः डित् जातः। डित् इति कृत्वा टेः इत्यनेन सखी इत्यत्र यः टिभागः कः? इकारः, सः लुप्यते। तदानीं किम् अवशिष्यते? सख् इति अवशिष्यते। प्रत्यये किमस्ति? आकारः अस्ति, मिलित्वा किं जायते? इति जायते खलु। तर्हि अनङ्सौ इति बृहत् सूत्रं किमर्थम्? सोर्डा इति लघुन्यासेनैव सखा इति अनङ्सौ इत्यस्य प्रयोजनं केवलं सखा इति साधनं। सख्युरङ्गस्य अनङ् स्यात् सौपरे, अन्यत्र क्वापि तस्य प्रवेशः नास्ति सूत्रस्य। तर्हि सखा इति पदसाधनार्थं यदि सोर्डा इति न्यासः अस्माभिः क्रियते तदानीमपि सखा इति पदं जायत एव। किमर्थम् अनङ्सौ इति बृहन्न्यासः कृतः इति आदौ अत्र जिज्ञासा। तत्र सोर्डा इति न्यासे
कृते इदानीम् अनङ्सो इत्यत्र अनङ् यः विहितः सः अनङ् अग्रिमेषु सूत्रेषु अपि गच्छति। ऋदुसनस्फुरदं सोनिः सां च इत्यादिषु सूत्रेषु अनङ् इत्यस्य अनुवृत्तिः गच्छति। इदानीम् यदि अनङ् इति अनङ्सो इति सूत्रं नास्ति तर्हि सोर् डा इति न्यासः कृतः तर्हि अयं न्यासः तत्रापि गच्छेत्। डा इति न्यासः कुत्र गच्छेत्? ऋतुसनस्फुरदं सोनिः सां च इत्यत्रापि डा इति न्यासः गच्छति। यदि डा तत्र गच्छति तर्हि अनङ् विधानं नास्ति, इदानीं डा विधानम् अस्ति। तर्हि उशनस् शब्दस्य उशनस् इति शब्दः तत्रापि गच्छति। तदानीम् उशनस् शब्दस्य किं स्यात्? उशनस् इति अस्ति, अनन्तरं सुस्थाने डादेशः कृतः, अनुबन्धः लोपः। इदानीं टेः लोपः, उशन् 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 प्लस् आ, उशन् प्लस् आ। इदानीम् इदमङ्गं कीदृशं जातं? नान्तं। नान्तं भवति इति कृत्वा सर्वनामस्थाने च असम्बुद्धौ इत्यनेन किं स्यात्? उपधायाः दीर्घः स्यात्। दीर्घे कृते किं स्यात्? उषा, उषान् आ मिलित्वा किं स्यात्? वस्तुतः किं भवति? उशना। एवं च सोर् डा इति न्यासे कृते अयं न्यासः तत्रापि गच्छेत्। ऋदुसनस् इत्थमेव पुरुदंसस् शब्दस्यापि तत्रापि विप्रतिपत्तिः स्यात्। पुरुदंसस् इति शब्दः, पुरुदंसस् इति शब्दात् यदि डा इति स्यात्, सुस्थाने डादेशः यदि स्यात्, तदानीं किं भवति? डित्वात् टेर् लोपः भवति। एवं च पुरुदंसस् इत्यत्र कः लुप्यते? अस् इति भागः लुप्यते। किम् अवशिष्यते? पुरुदंस्। पुरुदंस् इति अवशिष्टः इति कृत्वा इदानीं सान्तमहतः संयोगस्य इत्यनेन किं स्यात्? दीर्घः स्यात् पुनः। एवं च तत्रापि अनिष्टं रूपं स्यात् सोर् डा इति न्यासे। तस्मात् प्राचीनैः यः न्यासः कल्पितः, अयं न्यासः प्राचीनैः कल्पितः सोर् डा इति न्यासः, इत्थं कल्पने एषु स्थलेषु दोषाः जायन्ते इति कृत्वा प्राचाम् अयं न्यासः चिन्त्यः इति दीक्षितः। पङ्क्तिं पठामः। भवन्तः पठन्ति वा अहं पठामि वा? भवन्तः पठन्ति, अभ्यासः स एव इदानीम्। अस्तु पठन्तु। कः पठति? अनङ्सौ सोहोडे सोर्डे इत्येव सिद्धे सोर्डा सोर्ड सन्धिः कृता। अस्तु चिन्ता नास्ति। सोर्ड इत्येव सिद्धे अनङ् विधानम् अन्यतोऽपि स्यादिति ज्ञापनार्थम्। तेन उशनसः सम्बुद्धौ अनङ् सिद्ध्यति इति प्राञ्चः तच्चिन्त्यम्। एवम् इदानीं तर्हि सोर्डा इति न्यासे कृते दोषास्तु जायन्ते वा? दोषास्तु जायन्ते। अतः इदानीम् अस्य ज्ञापनम् अन्यथा वदति। सोर्डा इति न्यासे कृते यद्यपि सखा इति शब्दः निष्पद्यते, तदानीं पुनः अनङ्सो इति न्यासः किमर्थं कृतः इत्युक्ते तस्य ज्ञापनं भिन्नं प्रतिपादयन्ति प्राञ्चाः। प्राचीनाः किं वदन्ति? यद्यपि सोर्डा इति न्यासेनैव सखा इति पदे जाते, तथापि अनङ्सौ इति सूत्रं कृतं। तद् अनङ्सौ इति सूत्रं किं ज्ञापयति? न केवलम् अयम् अनङ् सखिशब्दात् भवति, न केवलं सुपरे एव भवति, अपि तु अन्य प्रकृतितः अपि भवेत्, अन्य प्रत्ययादपि भवेत् इति एकं ज्ञापयति। गृहीतं न गृहीतम्? इदानीं सोर्डा इति प्रथमकल्पे, अहं द्वितीयकल्पे आदौ उक्तवान्, इदानीं प्रथमकल्पे चिन्तयामः। इदानीं सखा इति शब्दसाधनवेलायां सोर्डा इति न्यासे कृतेपि सखा इति शब्दः जायते। तर्हि अनङ्सो इति किमर्थम्? तर्हि अनङ्सो इति सूत्रं व्यर्थं। व्यर्थं सत् किं ज्ञापयति? यत् अयम् इदं विधानम् अनङ् विधानं किं स्यात्? अन्य प्रकृतितः अपि स्यात्। अर्थात् न केवलं सख्युः अङ्गादेव स्यात्, न केवलं सौपरे एव स्यात्, अथ च अन्यस्याः प्रकृतितः अपि अनङ् स्यात्। न केवलं सु प्रत्ययादपि स्यात्, अन्य प्रत्ययपरमपि अनङ्गादेशः स्यात् इति इत्थं ज्ञापयति इति के वदन्ति?
प्राचीनाः वदन्ति तच्चिन्त्यमिति वदति सः कथम् इति तेन उशनसः सम्बुद्धो अनं सिद्ध्यति इति प्राञ्चः उशनस् शब्दस्य सम्बुद्धौ सौपरे उशनस् शब्दस्य इदानीं यतोहि अनेन सूत्रेण किं ज्ञापितं यत् अन्यस्याः प्रकृतितः अपि अनं स्यात् न केवलं सुप्रत्ययात् अपि तु अन्यप्रत्ययादपि अनं स्यात् इति ज्ञापितं तस्मात् उशनस् शब्दस्य सम्बुद्धौ सौपरे अपि किं स्यात् अनङ्गादेशः स्यात् एवं च उशन शब्दात् यदा सम्बुद्धौ सुविभक्तिः भवति तदानीमपि अनङ्गादेशः प्राप्नोति वस्तुतः अनं विधानं तत्र अन्यथा वार्तिककृता कृतमस्ति उशनस् शब्दस्य सम्बुद्धौ अनं विधानम् अन्यरीत्या वार्तिककृता कृतमस्ति अस्य सम्बुद्धौ वा अनं न लोप वा अस्य सम्बुद्धौ नाम अस्य शब्दस्य उशनस् शब्दस्य सम्बुद्धौ वा अनं भवति अनन्तरं न लोपोऽपि विकल्पेन भवति इति उच्यते इदानीं तस्मिन् वार्तिके यत् अनं विधानं तत् न कर्तव्यं भवति यतोहि अनेन ज्ञापनेनैव इदानीम् अनं आगतम् अनेन अनंसो इति सूत्र ज्ञापनेनैव एतद् आगतं किम् आगतं यद् अन्यस्याः प्रकृतितः अपि अनं स्यात् न केवलं सख्युः अङ्गादेव अनं स्यात् न केवलं सुविभक्ति परतः एव अनं स्यात् अपि तु अन्यस्याः प्रकृतितः अपि स्यात् तेन उशनस् शब्दस्यापि सम्बुद्धौ सोपरे अनं स्यात् इति अनेन सूत्रेणैव आगतं तर्हि तस्मिन् वार्तिके यत् अनं विधानं तद् न कर्तव्यं भवति केवलं तस्मिन् सूत्रे यत् विकल्पेन अनं कृतं तद् वैकल्पिकविधानं कर्तव्यम् अग्रे शब्दरत्नकारः तस्मिन् विषये वदति एतावता किं जातं प्राचीनैः अनंसौ इति सूत्रेण किं ज्ञापितम् अन्य न केवलं सख्युः अङ्गात् एव अनं स्यात् सुपरतः अनं स्यात् अपि तु अन्यस्याः प्रकृतितः अपि अनं स्यात् सुभिन्न प्रत्ययतः परमपि अनं स्यात् इति आगतम् अनं सिद्ध्यति इति प्राञ्चः तच्चिन्त्यं प्राचीनैः या कल्पना कृता यद् ज्ञापितं तत् किञ्चित् चिन्तनीयमस्ति किमर्थम् इत्युक्ते पठतु सोः डा इत्युक्ते हि ऋदुशनस् इत्युत्तरसूत्रेणापि डा स्यात् ततश्च उशना इत्यत्र सर्वनामस्थाने चासम्बुद्धौ इति दीर्घः स्यात् अयं विषयः अस्माभिः चर्चितः तदानीं किं स्यात् सोर्डा इति यदि न्यासः सोर्डा इति न्यासः स्यात् तदानीं किं स्यात् सन्न्यासः ऋदुशनस्फुरदंशु अन्यासां च इत्यत्रापि गच्छेत् तत्रापि किं डा विधानं स्यात् यदि डा विधानं तर्हि उशनस् शब्दादपि डा स्यात् यदि डा कृते पुनः किं स्यात् टेः लोपे कृते उपधायाः दीर्घः स्यात् पुरदंस इत्यत्र सान्तमहतः इति दीर्घः स्यात् यद्वा संज्ञापूर्वको विधिरनित्यः इति वा अङ्गवृत्तपरिभाषया वा समाधानं बोध्यम् तर्हि एतावता किम् आगतं तर्हि एते दोषाः सम्भवन्ति यदि सोरडा इति न्यासः क्रियते तर्हि एतेषु स्थलेषु एते दोषाः सम्पद्यन्ते तर्हि अयं न्यासः नाङ्गीकर्तव्यः वा इति चेत् तस्य समाधानं किञ्चित् वदति सोर्डा इति पक्षतः एव समाधानं वदति दीक्षितः मनोरमायां संज्ञापूर्वको विधिरनित्यः इति काचित् परिभाषा विद्यते संज्ञापूर्वको विधि संज्ञा विधाय यदि किञ्चन विधानं क्रियते तादृशः विधिः सर्वत्र न भवति अनित्यः सः विधिः इदानीं दीर्घः कथं भवति साक्षात् दीर्घः न भवति कस्य दीर्घः भवति स्थाने उपधायाः दीर्घः भवति कस्य दीर्घः भवति तर्हि सर्वनामस्थाने परे कस्य दीर्घः उपधाय तर्हि उपधायाः दीर्घः इत्युक्ते आदौ उपधा संज्ञा विधेया एवं उपधा संज्ञां विधाय तस्य दीर्घविधानम् इत्युक्ते संज्ञापुरस्सरम् अत्र विधिः भवति अतः संज्ञापूर्वकविधिः किं भवति अनित्यः भवति
तत्र परिभाषेन्दुशेखरे संज्ञापूर्वको विधेः अनित्यत्वम् इति परिभाषा। संज्ञा किमते और गुणः इति तत्र उदाहरणम् और गुणः इति सिद्धे ओरोत् इति सिद्धे और गुणः इत्यत्र गुणः विधीयते, तेन स्वायम्भुवम् इत्यत्र गुणः न भवति, उमङ्गादेशः भवति इति तत्र अस्याः परिभाषाः विषये चर्चा विहिता। न वद तत्र न गच्छामि, तत् महान् विषयः गच्छति तत्र। एतावत् मात्रम् इदानीं धारयन्तु यत् संज्ञापूर्वकः विधिः अनित्यः भवति। संज्ञापूर्वकविधिः अत्र उपधा संज्ञापुरस्सरं दीर्घविधानं जायते इति कृत्वा अयं विधिः अनित्यः। अतः यः सोर्डा इति न्यासे यः दोषः कल्पितः, कः दोषः कल्पितः? उपधायाः दीर्घः स्यादिति, उषाना इति स्यादिति, स दोषः इदानीम् अनया परिभाषया वारितः। संज्ञापूर्वको विधिरनित्य इति वा अंगवृत्तपरिभाषया वा समाधानं बोध्यम्। संज्ञापूर्वको विधि अनित्यः इति परिभाषा भाष्यकृता क्वापि नोल्लिखिता। संज्ञापूर्वको विधिः अनित्यः इति परिभाषा भाष्यकृता कुत्रापि सम्मतिः न प्रदर्शिता। अतः अस्याः परिभाषा विषये परिभाषेन्दुशेखरेपि तथा रुचिः न प्रदर्श्यते, यतोहि भाष्यकारैः क्वापि इयं परिभाषा नोल्लिखिता वर्तते। तर्हि यतोहि भाष्यकृता परिभाषा नोल्लिखिता, तर्हि अस्याः परिभाषायाः प्रामाण्यं तथा प्रामाण्यं नास्ति इति कृत्वा तर्हि अपरं समाधानं वदति। किम्? अंगवृत्तपरिभाषया अंगवृत्तो पुनर्वृत्तावविधिः, इयम् अपरा काचित् परिभाषा। अनया परिभाषया किम् उच्यते? पुनर्वृत्तावविधिः। अनया परिभाषया किम् उच्यते? एकवा सकृत् अंगकार्यं जातं चेत् पुनः अंगकार्यं न भवति। सकृत् अंगकार्यं जात अंगवृत्तं निष्पन्नं, वृत्तं नाम तत्र निष्पन्नम् इत्यर्थः। एकवारम् अंगकार्यं निष्पन्नं चेत् पुनः अंगोद्देश्यकं कार्यं न भवति। अत्र अंगोद्देश्यकं कार्यम् एकवारं जातमस्ति। कुत्र? उसनश् इत्यत्र किं जातमस्ति? टेः लोपः कृतः, टेः लोपः कृतः। एवं च अंगवृत्तं कार्यम् एकवारं निष्पन्नं, पुनः उपधा अंगकार्यम्, अतः उपधा दीर्घः न क्रियते, उपधा दीर्घः न क्रियते। एवं च सोर्डा इति न्यासे यः दोषः उद्भावितः भवति, कः दोषः? उशनस् इत्यत्र उपधायाः दीर्घः स्यात्, अथवा पुरुदंशस् इत्यत्रापि सान्तमन्तः संयोग इति यदि दीर्घः स्यात्, स दोषः अनया परिभाषया बाध्यते। तर्हि एतावता किम् आगतं? किञ्चित् शास्त्रकारस्य हृदयं ज्ञातव्यं। शास्त्रकाराः सर्वं मुक्ततया न वदन्ति। एतावता किम् आगतं? दीक्षितस्य अभिमतं सोर्डा इति न्यासोऽपि भवतु, चिन्ता नास्ति। एतावता आगतम्। आचार्याणाम् इंगितेन चेष्टितेन निमिषितेन ज्ञातव्यं भवति। भाष्यकृता बहुधा उच्यते, आचार्याः सर्वं न मुक्तकण्ठेन वदन्ति, एवं करोतु एवं करोतु एवं करोतु इति। किञ्चित् आचार्याणाम् इंगितं चेष्टितं निमिषितं ज्ञातव्यं भवति अस्माभिः। अतः अनेन कल्पेन एतावता आगतं यत् सोर्डा इति न्यासः, यः न्यासः प्राचीनैः कृतः, दीक्षितैः तावत् अत्र अयं न्यासः सामान्यतः अङ्गीकृतः। अवगतम्? तत्र ऋतुसनस् एवं च पुरुदंश इत्यत्र आपत्तिः भवति। यदि सूत्रं सौ एव कुर्मः, सौ इति कुर्मः, तस्य व्याख्यानम् एवं कुर्मः, नाम सख्यु अङ्गस्य अनङ् स्यात् सौ परे एव। अत्र एवकारेण ऋतुसनस् पुरुदंशो अन्यसां च तत्र अनङ् भवतु। एवकारः कुतः आयाते? न, व्याख्यानम् एवं कुर्मः, व्याख्यानतो विशेषप्रतिपत्तिः, कथं? नाम अत्र लाघवं भवति। व्याख्यानतो विशेषप्रतिपत्तिः नहि सन्देहादिते शिष्टकृत व्याख्यानं स्यात्। एवकारेण अत्र एवकारः कुतः आयाति? कथं नियमः? एवकारेण नियमः एवकारेण प्रकल्पते। एवं अनुकर्षणं कुर्मः। ऋतुसनस् पुरुदंशो अन्यसां च इत्यस्मात् सूत्रात् अनङ् इत्यस्य अनुकर्षणं कृत्वा
तत्र अनङ् इत्यस्य अनुकर्षणार्थम् एवकारः योजनीयः। किमिति कुत्र कुत्र अनुवृत्तिः भवति? हा तत्र अनुवृत्तिः मा भूत्, मा भूत्वा तेनैव सूत्रेण करणीयः। केन सूत्रेण? रुद्धसनस्फुरदंसोऽन्यः तत्र पुनः अनङ् इति ग्रहणं कर्तव्यं तर्हि। कर्तव्यं। तस्मात् तर्हि इदानीं पुनः गौरवं खलु पुनः सूत्रस्य लाघवं भवति। कथम् अनङ् इति पृथक् तत्र ग्रहणं चेत् गौरवमेव खलु, लाघवं कथा अत्र इदानीं सोर्डा इति न्यासस्यापि न्यासः शब्दरत्नकारेण अङ्गीक्रियते, लाघवं नास्ति इति वदति। अनङ् इति अनङ्सौ इत्यत्र यावत्याः मात्राः सन्ति, सोर्डा इत्यत्रापि तावत्याः मात्राः सन्ति, अतः लाघवं नास्ति इति अग्रे वदति। किञ्च भवदुक्तरीत्या इदानीम् अनङ् अत्र सोर्डा इति कृत्वा तत्र पुनः अनङ् ग्रहणे अनुवृत्तिः गच्छति। डा न कुर्मः, केवलं सौ कुर्मः। अस्य सूत्रस्य व्याख्यानम् एवं कुर्मः, नाम सख्युअङ्गस्य सौ परे एव अनङ् स्यात्। अत्र एवकारे अस्मिन् सूत्रे अनङ् इति ऋतुसनस्फुरदंसोऽन्यसं चेत् अनुकर्षणं स्यात्, तस्मात् एव तत्तु द्रविडप्राणायाममेव भवति। तत्र लाघवं न भवति, तत्र लाघवं न भवति। अनङ् वरं ततः अनुकर्षणापेक्षया इतः अनुवृत्तिः सौ इत्यस्य सूत्रस्य लाघवं नाम सौ इति अत्र भवद्दृष्ट्या लाघवं दृश्यते, परन्तु गौरवं तु आपाद्यते एव, यतोहि तत्र पृथक्तया अनङ् तु अवश्यं ग्रहणं कर्तव्यमेव। तत्र कृत्वा अनुकर्षणं कृत्वा ततः वरं भवति अत्रैव अनङ् कुर्वन्तु तर्हि। तत्र अनङ् करणापेक्षया अत्र अनङ् वरं खलु, नो चेत् तदर्थम् अन्यः प्रयासः कर्तव्यः भवति, अनुकर्षणरूपः प्रयासः कर्तव्यः भवति। अस्तु समीचीनम्। एवं वादे वादे जायते एवं तत्र प्राचीनैः यदुक्तं सोर्डा इत्येव सिद्धे अनङ् विधानं तत्र ज्ञापनार्थं भवति इति। तत्र तेन उष्णसः सम्बुद्धौ अनङ् सिद्ध्यति इति। तत्र इदं यदि क्रियते अनङ् इति तस्मात् सर्वस्मात् अपि प्रातिपदिकात् तत्र अनङ् स्यात्। तेन तत्र उष्णसः इत्यत्र यः वार्तिकः अनङ् वृत्तौ पुनर्वृत्ताविधि उष्णसम्बुद्धौ अपि पक्षे अनङ् किमिति उष्णसम्बुद्धौ अपि पक्षे अनङ् इष्यते इति। हाँ अस्य वा सम्बुद्धौ अनङ् वा लोपश्च वा तेन तद् एतत् चिन्त्यमस्ति इति। किं चिन्त्यं? वार्तिकं चिन्त्यं नास्ति। वार्तिक इदानीम् अग्रे शब्दरत्नकारेण किम् उच्यते, तस्मिन् वार्तिके विधानत्रयम् अस्ति। किं किम् अस्ति? एकम् अनङ् विधानं, तस्य वैकल्पिकविधानं, विकल्पेन न लोपः, विधानत्रयं तेन वार्तिकेन क्रियते। इदानीम् अनेन सूत्रेणैव अनङ् सिद्धे, अनेन सूत्रेणैव अनङ् सिद्धे, तर्हि किमुच्यते? अन्यप्रकृतितः अपि भवति। अनेन सूत्रेण अनङ् सिद्धमेव न, यतोहि तत्र षट्कुरसम्बुद्धौ अस्ति, असम्बुद्धौ इत्यस्य निवृत्तिः आयाति, तत्र सम्बुद्धिः भिन्नं सौकर्य इत्यर्थः जायते, तर्हि सम्बुद्धौ अनङ् प्राप्तमेव न। तदेव खलु, तदेव ज्ञापयति, सूत्रं ज्ञापयति। सोर्डा इति न्यासे कृते यदि सखा इति पदं जायेत तर्हि अनङ्सो इति विधानं किमर्थं? तद् व्यर्थीभूय ज्ञापयति। असम्बद्धो इति इदानीम् अनेन सम्बद्धः नास्ति इति ज्ञापयति खलु। व्यर्थीभूय किमपि ज्ञापयति खलु, ज्ञापनम् इत्थम् अस्ति। किमस्ति? अन्यस्याः प्रकृतितः अपि भवेत्, अन्य प्रत्ययपरतः अपि भवेत् इति ज्ञापनं भवति खलु। एवं च संज्ञापूर्वको विधिरनित्यः इति वा इति कथनेन किञ्च इति कथनेन तत्र किञ्चित् अस्वारस्यं शास्त्रकारणम्, अतः अपरं समाधानमपि ददाति। अङ्गवृत्तपरिभाषया वा समाधानं बोध्यम् इति उच्यते। तर्हि एतावता सोर्डा इति न्यासः दीक्षितेन तावत् सामान्यतः अङ्गीकृतः खलु। किञ्चित् शब्दरत्नं पश्यामः। शब्दरत्नं युगपदेव पठन्ति वा अन्तिमे पठन्ति? किं कथम्? ओ क्रमशः मूलम् आदौ समाप्यते तथा वा? तथा चेत्
हाँ? अस्तु इति वा इतः परम् अस्मिन् सूत्रे इतोपि किमपि नास्ति इति मन्ये मनोरमायां समाप्तम् अस्मिन् सूत्रे मनोरमा मूलं समाप्तं शब्दरत्नं कः पठति अनुसिद्ध्यतीति वैकल्पिकत्वमात्रं तु वाचनिकमिति तद्भावः हाँ संज्ञापूर्वक इत्यस्य भवतु एतावत् भवतु अग्रे पुनः पश्यामः अयं विषयः चर्चितः एव अनं सिद्ध्यति कथं सिद्ध्यति सोर्डा इति न्यासेनैव सिद्धे पुनः अनं विधानं किं ज्ञापयति अन्यस्याः प्रकृतितः अपि भवति अनेन कुत्र अनं सिद्ध्यति उक्तं खलु उशनसः अनं सिद्ध्यति तं संकेतं पश्यन्तु मूले अनं सिद्ध्यति इति प्राञ्चः खलु एवं च इदानीम् अनं सौ इत्यनेनैव कुत्र उशनस् इत्यत्रापि सम्बुद्धौ अनं सिद्ध्यति तमेव अंशं स्वीकृत्य अत्र शब्दरत्नकारेण उच्यते अनं सिद्ध्यति अवगतं नावगतं तेन उशनशः सम्बुद्धौ अनं सिद्ध्यति इति प्राञ्चः अनं सिद्ध्यति इति यः कल्पः यः अंशः तम् अंशमत्र व्याख्याति अनं प्राचीनानां मते अनं सिद्ध्यति कथम् अनं सिद्ध्यति ज्ञापकात् किं ज्ञापयति अन्यस्याः प्रकृतितः अपि भवति अन्य प्रत्ययपरतः अपि भवति इति एवं च अनं सिद्ध्यति तर्हि उशनस् शब्दस्य सम्बुद्धौ अनं सिद्ध्यति इति अस्य अंशस्य अर्थः वैकल्पिकत्वमात्रं तु वाचनिकम् इति तद्भावः वैकल्पिकत्वम् इत्युक्ते तेन वार्तिकेन किं किं विहितमासीत् अस्य सम्बुद्धौ वा अनं न लोपश्च वा तेन वार्तिकेन वस्तुतः किमुच्यते उशनस् शब्दविषये विकल्पेन अनं विकल्प तस्य वैकल्पिकत्वं किञ्च न लोपः विकल्पेन भवति न लोपः विकल्पेन भवति इदानीम् अनं विधानम् अनेन यदि सूत्रेण ज्ञापनेन सिद्धं तर्हि तेन वार्तिकेन किं वक्तव्यं भवति केवलम् अनं विधानं विकल्पेन भवति वैकल्पिकत्वं तेन वार्तिकेन कल्पनीयम् अनं विधानं तु सिद्धम् अनेनैव तर्हि इदानीं तेन वार्तिकेन किं साधनीयमस्ति केवलं वैकल्पिकत्वं साधनीयं किञ्च न लोपश्च विकल्पेन साधनीयं खलु तदेव वदति अनं सिद्ध्यति इति वैकल्पिकत्वमात्रं तु वाचनिकम् इति तद्भावः अतः तेन वार्तिकेन इदानीम् अतः उशनस् शब्दस्य सम्बोधने त्रीणि रूपाणि भवन्ति जानन्ति उशनस् शब्दस्य वदतु हे उशना हे उशनन् हे उशना हाँ हे उशना हाँ। हे उशनन् हे उशना हाँ हे उशना हे उशनन् हे उशनन् हे उशना उशन विसर्गः न भवति कथम् इदानीम् अनेन वार्तिकेन इदानीं शब्दरत्नस्य भावः अवगन्तव्यः इत्युक्ते सः शब्दः अवगन्तव्यः सम्बोधनस्य प्रक्रिया अवगन्तव्या कथं भवति इदानीम् उशनस् शब्दः अस्ति सामान्यतः सु अस्ति सम्बोधने सु अस्ति उशनस् शब्दस्य सु कृते किं जातम् इदानीं सामान्यतः सोर्लोपः सम्बोधने सु लोपः लोपे कृते किं जातं किं किं जायते रूपम् उशना उशना हाँ। उशनन् उशना उशना हाँ? अनं भवति अनं भवति विकल्पेन भवति यस्मिन् पक्षे अनं भवति सुपरे अनं भवति उशनस् स्थाने अस्थाने अनङ् आदेश एवं च उशनन् उशनन् प्लस सु उशनन् प्लस सु इत्यवस्थायां उपधायाः दीर्घे कृते उशनान् प्लस सु सलोपे नलोपे च उशना इति पदम् उशना इति पदम् अनङ् आदेशः विकल्पेन भवति अनङ् आदेशः विकल्पेन भवति एवं च यस्मिन् पक्षे न लोपः अपि भवति किं भवति न लोपः विकल्पेन भवति इदानीम् उशनन् उशनन् अनङ् अनङ् अनन्तरं सु अस्ति अस्मिन् पक्षे सुलोपे कृते उशनन् अनङ् उशनन् सु न लोपः न भवति अस्मिन् पक्षे न लोपः विकल्पः खलु यस्मिन् पक्षे न लोपः भवति तस्मिन् पक्षे उशन्न यस्मिन् पक्षे लोपः न भवति तस्मिन् पक्षे
उशनन् एवं च उशनन् उशन अनन्तरम् उशन इति रूपत्रयं तत्र सम्बोधने भवति। इत्थं तेन वार्तिकेनैव न लोपः विकल्पः कृतः। उशनन् इति पदम् अनं कृते सति एवं अनं यदा न क्रियते तदा उशनः इति भवेत्। किम् अनं यदा न क्रियते हा। तदापि विकल्पेन भवति। एवं तस्मात् उशनः इति भवेत्। उशनः सो हा। इत्यादिना लोपः। हम्म। उशनः हम्म। सोरुत्वे विसर्गे उशनः इति भवेत्। न किम् अनङ् आदेशः यस्मिन् पक्षे न भवति हा तस्मिन् पक्षे इति भवेत्। कथं हा सो लोपः। हा से प्रकृति हा एवं उशनः इति स्यात्। एवं च उशनः उशनन् उशनः उशन हा उशन अनं विकल्पेन न लोपः विकल्पेन खलु अच्छा यस्मिन् पक्षे न लोपः तस्मिन् पक्षे उशन यस्मिन् पक्षे न लोपः नास्ति तस्मिन् पक्षे उशनन् उशनन् अपरस्मिन् पक्षे उशनः खलु एवं च रूपत्रयं भवति। इदानीं किं जातं किमिति न चतुष्टयं किमर्थं भवति हा एवम् असम्बुद्धो अतः दीर्घः न भवति एवम् एवम् इत्थञ्च शब्दरत्नकारेण किम् उच्यते अनङ् आदेशः तेन ज्ञापनेनैव सिद्ध्यति अतः अनेन वार्तिकेन तावत् केवलं किं वक्तव्यं भवति वैकल् सोर्डा मध्ये किमर्थं भ्रमति अनेन वार्तिकेन तावत् वैकल्पिकत्वं विधेयम् अनङ् आदेशस्य वैकल्पिकत्वं न लोपश्च विकल्पेन भवति इति एतावत् मात्रं वक्तव्यम् अनङ् विधानं पृथक् तेन वार्तिकेन कर्तव्यं नास्ति। अवगतम्? अग्रे अग्रे ज्ञापूर्वक इत्यस्य भाष्य अस्पष्टत्वात् अङ्गवृत्तैति। तर्हि इदानीं किं जातं सोर्डा इति तर्हि एवं सिद्धे सोर्डा इति न्यासः कृतः सोर्डा इति न्यासे कृते दोषाः भवन्ति इति उक्त्वा तस्य समाधानं दीक्षितेन उक्तं किम् उक्तं यत् संज्ञापूर्वको विधिरनित्यः इति संज्ञापूर्वको विधिरनित्यः भवति तस्य विषये शब्दरत्नकारः भवति संज्ञापूर्वको विधिरनित्यः इति परिभाषा भाष्ये क्वापि न दृश्यते अतः तेन समाधातुं न शक्यते संज्ञापूर्वक इत्यस्य भाष्य अस्पृष्टत्वात् अतः अपरं समाधानं विहितम् अङ्गवृत्त पुनर्वृत्ता न विधि अङ्गवृत्त इति परिभाषा। इदानीम् अङ्गवृत्तपरिभाषया तावत् दीक्षितेन किम् उक्तम् एकवारम् अङ्गकार्ये कृते पुनः अङ्गकार्यं न भवति इति अत्र रुचिः नास्ति शब्दरत्नकारस्य अत्र रुचिः नास्ति अङ्गवृत्तेति किञ्चित् मूलं शब्दरत्नम् अङ्गवृत्तेति इयम् अगतिकगतिः सोर्डा इति न्यासे लाघवाभावश्च ऋत्वसामर्थ्यात् टिलोपकल्पने गौरवञ्च अङ्गवृत्तपरिभाषा तु अगतिकगतिः यत्र गतिः नास्ति तदानीम् इयं परिभाषा आश्रयणीया भवति अतः अनया परिभाषया सोर्डा इति न्यासस्य समर्थनं न वरं न श्रेयसे कल्पते किञ्च किमर्थं सोर्डा इति न्यासः भवद्भिः कल्प्यते किञ्चित् लाघवं स्यात् इति कृत्वा वस्तुतः लाघवमेव नास्ति कथं सोर्डेति न्यासे लाघवाभावश्च कथं सोर्डा इत्यत्र कति मात्राः भवन्ति किञ्चित् सार्धपञ्च अनङ् अतः लाघवे जाते खलु न्यासान्तरकल्पनं स्यात् इदानीं पाणिनिना अनङ् सौ इति सूत्रं विहितं भाष्यकृद्भिः बहुत्र न्यासान्तरकल्पना कृता किमर्थं कृता तत्र किञ्चित् लाघवं कल्पयितुम् अत्र सोर्डा इति न्यासेपि सार्धपञ्चमात्राः अनङ्सो इत्यत्रापि वर्णाः न गणयितव्याः मात्राः
अनंशो इति वर्णाः अधिकाः सन्ति, सोर्डा इत्यत्र वर्णः न्यूनः अस्ति तथा न। मात्रा यदि मात्रां गणयामश्चेत् तत्र सार्धपञ्चमात्रा तत्रापि अस्ति, अत्रापि सार्धपञ्च। एवञ्च लाघवाभावोऽपि न। अतः न्यासान्तरकल्पनम् अनुचितम्। यतोहि आचार्याणां तद् बुद्धिरादि इति सूत्रे वदति। प्रमाणभूत आचार्यः दर्भपवित्रपाणिः शुचावकाशे प्राङ्मुखोपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म। न एकेनापि वर्णेन नहि तत्र वर्णेनापि अनर्थकेन भवितव्यं, किं पुनर्यथा सूत्रेण इति। महाभाष्यकार यदा बुद्धिरादि सूत्रविषये आक्षिपति तदा वदति तत्र नहि महता परिश्रमेण सूत्राणि रचयति स्म, तत्र नहि वर्णेनापि अनर्थकेन भवितव्यं, किं पुनर्यथा सूत्रेण। अतः न्यासान्तरकल्पनं चेत् तत्र किञ्चित् प्रयोजनं स्यात्, किञ्चित् लाघवं स्यात्, तदानीम् अस्तु न्यासान्तरकल्पनं भाष्यकाराणां चेत् उत्तरोत्तरमुनीनां प्रामाण्यं कीदृशा वयं स्वीकर्तुं शक्नुमः। अत्र तु तथा स्थितिः नास्ति, लाघवाभावः। अतः इयं कल्पना न समीचीना इति कस्य मतं? दीक्षितानां मतं किम्? एवं लघु लघु अंशः ज्ञातव्यः। स्पष्टतया आचार्याणां कस्य आचार्यस्य कः आशयः इति केवलं पङ्क्तिपाठेन अस्तु अवगतः, परन्तु अत्र आचार्यस्य हृदयं किम्, अत्र आचार्यस्य हृदयं किम् इति ज्ञातम्। अत्र मतभेदः जातः। यत्र सोर्डा इति न्यासम् अङ्गीकुरुते, कः अङ्गीकुरुते? तत्र शब्दरत्न कृता तु सोर्डा इति न्यासेन लाघवं नास्ति, तस्मात् गौरवं नास्ति, परन्तु न्यासान्तरकल्पनस्य अप्रयोजकत्वात् प्रयोजनं नास्ति। सोर्डा इति न्यासे तस्मात् उशनसोनं तद्वैकल्पिकत्वं च चिन्त्यमेव। तस्मात् उशनसो अनं तद्वैकल्पिकत्वं यद् उच्यते, उशनशब्दस्यापि किं स्यात्? अनं स्यात्, तस्य विकल्पेन स्यात् इति यत् सर्वं भवद्भिः उपस्थापितं तत् किञ्चित् चिन्त्यमेव। भाष्य अनुक्तत्वात् इति प्रामाणिकाः। भाष्ये क्वापि अस्मिन् विषये चर्चा नास्ति इति कृत्वा प्रमाणपदवीं नाधिरोहति। इयं चर्चा प्रमाणपदवीं नाधिरोहति इति वदति। उक्तं खलु उशनशब्दात्, इदानीम् उक्तं खलु उशनशब्दात् सम्बुद्धौ सौ परे अनं विधीयते, तस्य पुनः वार्तिकेन अनं विकल्पेन अनं विधीयते, न लोपश्च विकल्पेन। इयं या चर्चा कृता सा चर्चा प्रामाणिकाः नाङ्गीकुर्वन्ति। इत्युक्ते तद् एकदेशी इत्युक्ते तत् वार्तिकं निरस्तं स्यात्, भाष्यकृद्भिः न अङ्गीकृतं स्यात्। अतः शब्दरत्नकारेण इत्थम् उच्यते तस्य अनं विधानं, तस्य वैकल्पिकत्वकल्पनम् इत्यादिकम् अत्र चिन्त्यमेव इति वदति। अनं इत्यस्य भवतु। न तथा न, तस्मिन् पक्षे न भवति, तत्र द्वे रूपाणि एवं तथा न भवति। यस्मिन् पक्षे न भवति तस्मिन् पक्षे न लोपः। इदानीं सामान्यतः एकं रूपम्, इदानीम् अनङ् इत्यादिकं न विहितं, तदानीं किम् उशनः इति जातं। यस्मिन् पक्षे अनङ् विहितं विकल्पेन अनङ् विहितं, विकल्पेन नादेशः, विकल्पेन अनङ् आदेशः, तदानीम् उशनन् न लोपश्च विकल्पेन च। यस्मिन् पक्षे न लोपः कृतः उशन उशनन् उशन उशनः, त्रीण्येव रूपाणि। इदानीं शब्दरत्नकृता तु तावत् प्रामाणिकाः नाङ्गीकुर्वन्ति एतत्। इत्युक्ते वैकल्पिकविधानम् अनं तस्य न लोपश्च विकल्पेन भवति इति यत् वार्तिककृता उक्तम्, एतत् सर्वं चिन्त्यं प्रयोजनमस्ति इति वदति।
भाष्य अनुक्तत्वात् भाष्ये अस्मिन् विषये तथा भाष्यकृता भाष्यकाराणां तथा सम्मतिः अस्मिन् विषये नास्ति इति कृत्वा अयं विषयः चिन्त्यः न भवति। सुतरां किमपि तद् उक्तं खलु तस्मात् उशनशो अनं तद् वैकल्पिकत्वं च उभयमपि चिन्त्यम्। एतावता अनं सौ इति सूत्रं समाप्तं शब्दरत्नेन सह। अग्रे कौमुद्यां तु अन्यान्यपि सूत्राणि सन्ति, परन्तु अत्र प्रौढमनोरमायां साक्षात् हल्ङ्याभ्यतिरिक्तः श्रुतिस्य प्रक्तम् हल् सूत्रम् आगतम्। अनेन सूत्रेण किं विधीयते? सुलोपः विधीयते। अनेन सूत्रेण सुलोपः सखा इति शब्दसाधनवेला हल्ङ्याभ्यः दीर्घात् सूतिसि अप्रक्तं हल् इति पञ्चपदात्मकम् इदं सूत्रम्। हल्ज्ञाभ्यः इति पञ्चम्यन्तं पदं, दीर्घात् इति विशेषणत्वेन प्रयुक्तं तदपि पञ्चम्यन्तं। विशेषणं कस्य भवति इति अग्रे इदानीं स्पष्टी भविष्यति। इदानीं तर्हि हल्ज्ञा तर्हि मूले कः अर्थः उपन्यस्तः दीक्षितेन? हलन्तात् परं किञ्चित् अर्थ कथम् अर्थः विहितः दीक्षितेन इति चिन्तयामि सूक्ष्मेक्षिकया। हलन्तात् परं दीर्घौ यौ ज्ञापौ। इदानीं दीर्घादिति विशेषणम् आसीत्, दीर्घादिति विशेषणम् आसीत्। दीर्घादिति विशेषणं न समुदायस्य, हल्ङ्याभ्यः इति समुदायस्य विशेषणं नास्ति। अतः अर्थः कथं प्रकल्पितः तेन? हलन्तात् परं पृथक्तया उपन्यस्तं दीर्घौ यौ ज्ञापौ तदन्ताच्च परम्। अतः हलन्त शब्दविषये दीर्घ इति विशेषणं न सम्भवति। अग्रे मनोरमायाम् उच्यते किञ्चित् पठन्तु। हल्ङ्याभ्यः दीर्घादित्येतं ज्ञापोरेव विशेषणं न तु हलो असम्भवादित्याह दीर्घाविति। इदानीं दीर्घात् इति यद् विशेषणं तद् विशेषणं कस्य अस्ति? ज्ञापोः विशेषणं, हलन्तस्य विशेषणं न। किमर्थम् इत्युक्ते असम्भवम्। विशेषणं कस्य भवति? संभवव्यभिचाराभ्यां स्याद् विशेषणम् अर्थवत्। संभवव्यभिचाराभ्यां स्याद् विशेषणम् अर्थवत्। यत्र संभवोऽपि भवति व्यभिचारोऽपि भवति तत्र विशेषणं कल्प्यते। यथा शीतलो वह्निः, शीतलो वह्निः। इदानीं वह्नेः विशेषणं शीतलः भवितुमर्हति। किमर्थम्? असम्भाव्यं, संभावना नास्ति। उष्णो वह्निः भवितुमर्हति। वक्तव्यस्य आवश्यकता नास्ति, यतोहि वह्निः सर्वदा उष्ण एव। अतः तस्य व्यभिचारः नास्ति, व्यभिचारो नास्ति। तत्र व्यभिचारोऽपि भवेत्, संभावनापि भवेत्। तादृशं पदं विशेषणं भवति, तादृशं पदं विशेषणं भवति। मधुरं जलम् इति वदामः। इदानीं मधुरं जलं चेत् माधुर्यं सम्भवति। क्षारत्वमपि तत्र व्यभिचारः अस्ति एव। जले न केवलं सर्वदा माधुर्यम् अस्ति, यथा वह्नौ सर्वदा उष्णत्वम् अस्ति, व्यभिचारः नास्ति, तथा जले माधुर्यमपि अस्ति, क्षारत्वमपि अस्ति, व्यभिचारः अस्ति। एवं च संभावना यत्र भवति, व्यभिचारः यत्र भवति, तादृशं पदं विशेषणं भवति। अत्र किं जायते? दीर्घः इति विशेषणं हलन्तस्य भवितुं नार्हति। किमर्थम्? असम्भवम्। यतोहि हलन्तः यः भवति सः अर्धमात्रिकः भवति, दीर्घस्तावत् अतः संभावना नास्ति इति कृत्वा अस्य विशेषणत्वेन न उक्तम्। अतः मूले दीक्षितेन कौमुद्यां किम् उच्यते? हलन्तात् परं पृथक्तया उक्त्वा दीर्घौ यौ ज्ञापौ तदन्ताच्च परम् इति दीर्घ इति विशेषणं ज्ञापोः एव कृतं। तदेव मनोरमाकारेण उच्यते
हल्ङ्याभ्यो दीर्घात् इत्येतत् न्यापोरेव विशेषणं न तु हलः असंभवात् इत्याह दीर्घौ इति। परमिति नत्विदं विहितविशेषणं यासाका इत्यादाव अव्याप्तेः। इदानीं किमुच्यते परमिति। परमिति पदं कथम् आगतम् अस्मिन् सूत्रे? सूत्रार्थः कथं कृतः? हलन्तात् परं दीर्घो यो ज्ञापो तदन्ताच्च परम्। परमिति पदं कथम् आगतम्? हल्ङ्याभ्यः इति पञ्चमी निर्देशात् तस्मात् इत्युत्तरस्य इति परिभाषया परमिति आगतम्। इदानीं परमिति आगतम्। इदं परं यदस्ति तत् विहितविशेषणं नास्ति। विहितविशेषणं नाम तस्मादेव विहितं स्यात्, तदानीं तद् विहितविशेषणं स्यात्। अर्थात् हलन्तात् विहितानां सूतिसि अप्लुप्तहलां लोपो भवति, यावन्तात् विहितानां सूतिसि अप्लुप्तहलां लोपो भवति इति अर्थं कल्पयितुं न शक्यते। तथा सति किं स्यात्? दोषः स्यात्। विहितविशेषणाङ्गीकारे दोषः स्यात्। कुत्र दोषः स्यात्? या सा इत्यादिषु दोषः स्यात्। कथम्? इदानीं यत् इति शब्दात् खलु सुप्रत्ययः विधीयते। यद् इति शब्दात् सुप्रत्ययः विधीयते। इदानीं यत् शब्दात् सुप्रत्यये कृते स्त्रीलिङ्गे तावत् यदादिनामः अजात्यतष्टाविति कृते या इति जाते इदानीं सुलोपः कर्तव्यः खलु, सुलोपः कर्तव्यः। इदानीं यदि विहितविशेषणम् अङ्गीक्रियते तदानीं दीर्घान्तात् इत्युक्ते दीर्घ आवन्तात् परं सु न विहितः खलु। कस्मात् विहितः? यत् शब्दात् विहितः। अग्रे आगच्छति तद् वदामः। तदानीम् अन्यत्र अतिव्याप्तिः भवति। यः सः इत्यत्र अतिव्याप्तिः भवति, मूले उच्यते। जस्ट् तर्हि यदि विहितविशेषणं स्यात् तर्हि किं स्यात्? दीर्घ आवन्तात् परं सोः लोपः स्यात्। तर्हि इदानीं या इति शब्दात् सुप्रत्ययः न विहितः। कस्मात् विहितः? तर्हि इदानीं सुलोपः न स्यात्, अव्याप्तः। सुलोपः तत्र अव्याप्तः। अव्याप्ति किं लक्षणम् अव्याप्तेः? लक्ष्यैकदेशावृत्तित्वं वा, इत्युक्ते एकस्मिन् देशे एव भवति, अन्यत्र तस्य प्रवृत्तिः नास्ति। अतः यत् शब्दात् यदा स्त्रीलिङ्गे सुप्रत्ययः क्रियते तदानीं तस्मात् अविहितत्वेन, तस्मात् सु न विहितः, या इति अङ्गात् सु न विहितः इति कृत्वा इदानीं सुलोपः न स्यात्। अस्तु, तर्हि यथा अनया उक्तं हलन्ताद् विहितं खलु, हलन्तं पदमपि अस्ति खलु अस्मिन् सूत्रे। हलन्तात् परं सूतिसि अप्लुप्तहलां लोपो भवति। तर्हि यत् इति शब्दः हलन्तशब्दः, तस्मात् परः सु अस्ति एव, लोपः भवत्येव खलु चेत्। यदि हलन्तात् परं विहितानां सूतिसि अप्लुप्तहलां लोपः विधीयते तदानीं पुल्लिङ्गे अपि आपत्तिः स्यात्। कथं? यत् इति शब्दः पुल्लिङ्गे, यदिति शब्दः तस्मात् सुविहितः। इदानीं हलन्तात् परं सुलोपः यदि उच्यते तर्हि पुल्लिङ्गे अपि किं स्यात्? सुलोपः स्यात्। वस्तुतः भवति वा? यदिति शब्दे यदा यत् शब्दात् यदा सुप्रत्ययः तदानीं त्यदादिनामः इत्यनेन य इति जाते सु तस्य ऋत्वे विसर्गे च यः इति रूपं भवति। सुलोपः कुतो न जातः? तत्र हलन्तमङ्गं नास्ति, ङन्तमङ्गं नास्ति, आवन्तमङ्गं नास्ति खलु। इदानीं यदि विहितविशेषणम् अङ्गीक्रियते तर्हि या सा इत्यत्र अव्याप्तिः इत्युच्यते। अस्तु, तर्हि हलन्तादङ्गात् परं सु अस्ति खलु, या सा इत्यत्र सुलोपः स्यात् इति चेत् पुल्लिङ्गे तावत् यदि हलन्तात् परं सुलोपः विहितविशेषणत्वेन अङ्गीक्रियते तर्हि पुल्लिङ्गे अपि यत् शब्दात् सुविहितः इति कृत्वा हलन्तात् परं सोः लोपः स्यात्, सोः लोपः स्यात्। अतिव्याप्तिः, तत्र अतिव्याप्तिः, तत्र अव्याप्तिः अत्र नापेक्षते। अत्र सुलोपो न भवति, परन्तु भवत् उक्तरीत्या किं स्यात्? अत्र सुलोपः स्यात्। न च तत्र हलन्ताद् विहितत्वेन निर्वाहः, यः सः इत्यादौ अतिव्याप्तिः। या सा इत्यत्र यदि हलन्ताद् निर्वाहः कर्तुम् इष्यते तदानीं यः स इत्यादौ अपि सुलोपस्य आपत्तिः स्यात्। तस्मात् विहितविशेषणं नाङ्गीकर्तव्यं खलु। केवलं हलन्तात् दीर्घं आवन्तात् परं सूतिसि एते अपृक्तहलाः सन्ति चेत् तेषां लोपः।
तेभ्यः विहितानामेव लोपः भवति इति आग्रहः नास्ति। अवगतम्? स्पष्टम्? न च तत्र हलन्ताद् विहितत्वेन निर्वाहः। यः सः इत्यादौ अतिव्याप्तेः, कर्ता इत्यादौ अव्याप्तिश्च। तथा चेत् कर्ता इत्यत्रापि अव्याप्तिः। यः सः इत्यादौ अतिव्याप्ति, सुलोपस्य आपत्तिः स्यात्। कर्ता इत्यत्र अव्याप्तिः स्यात्। कथं? कस्मात् सुविधीयते? कर्तृ इति शब्दात् सुविधीयते। तर्हि कर्तृशब्दः हलन्तो वा, ञन्तो वा, आवन्तो वा, तर्हि कर्ता इत्यत्र सुलोपः कथं स्यात् यदि विहितविशेष? वस्तुतः किम् उच्यते? कर्तृ इति शब्दात् सुकृते अनङ् आदेशे कृते कर्तन् इति भवति। इदानीं नान्तं हलन्तं जातम् इति कृत्वा सुलोपः क्रियते। कर्ता इत्यत्र सुलोपः कथं क्रियते? हलन्तमङ्गं भवति। कर्तृ ऋकारस्य स्थाने ऋतुसंस्कृतं स्वनेषां च इत्यनेन अनङ्गादेशे कृते कर्तन् इति भवति। इदानीं हलन्तमङ्गं जातं, हलन्तात् परं सोहल्लुक् भवति। इदानीं भवदुक्तरीत्या यदि विहितविशेषणम् अङ्गीक्रियेत तदानीं किं स्यात्? अत्र लोपः न स्यात्। यतोहि कस्मात् सुविहितः? कर्तृ इति ऋकारान्तात् शब्दात् सुविहितः। स न हलन्तः न वा ज्ञन्तः न वा आवन्तः, तस्मात् सुलोपः न स्यात्। कर्ता इत्यादौ अव्याप्तिश्च इति भावः। हलिति तस्य च सुतित्येवं रूपत्वमेकदेशविकृतन्यायेन बोध्यं लुप्यत इति। यद्यपिह लोपो व्योः इत्यतो लोप इत्यनुवर्तते तञ्च तत्र भावसाधनं तथापिह कर्मसाधनं। क्षण मूलं पठामः वा आदौ? तदानीं संगतिः न गच्छति। यः भागः मनोरमायाः पठितः सः भागः शब्दरत्नस्य चेत् संगतिः किञ्चित् भवति। इत्युक्ते आचार्याणाम् आशः ज्ञातुं शक्यते। न गच्छति वा? न समापयामि, अहं समापयामि, चिन्ता मास्तु, अहं समापयामि। अवश्यं दिनचतुष्टये अहं मद्भागः समापयिष्यामि। इत्युक्ते सौकर्यं स्यात्। अत्र मनोरमाकारः कार्येण किम् उच्यते? शब्दरत्नकारणेन। तदानीं संगतिः ज्ञातुं शक्यते। मूलम् अहं समापयिष्यामि। मूलं किं? सशब्दरत्नं समापयिष्यामि। नहीं तो रात को भी पढ़ेंगे, है ना, लेकिन खत्म करके ही जाएंगे। हाँ, अस्तु तर्हि एवं स्यात्। यदि विहितविशेषणं स्यात् कुत्र सर्वं मनसि स्थापयन्तु। कुत्र स्यात्? या सा इत्यत्र अव्याप्तिः स्यात्, यः स इत्यत्र अतिव्याप्तिः स्यात्, अनन्तरं कर्ता इत्यत्र अव्याप्तिः स्यात्। तस्मात् विहितविशेषणं नाङ्गीकर्तव्यं। हाँ, किञ्चित् शब्दरत्नं चेति। हाँ, ओ अग्रे अस्ति चेत्। हाँ, हाँ, तत्र हलिति मूलं शब्दरत्नं पठति। चेति तस्मादित्युत्तरस्य इति। चेति इति कस्य संकेतः? मनोरमायां चेति इति उक्तं। कर्ता इत्यादौ अव्याप्तिश्चेति च इति चेति उक्तं। तत्र शब्दरत्नकारस्य आशयः। चेति इति लिङ्गं कुत्र अस्ति? कर्ता इत्यादौ अव्याप्तिश्च इति। तत्र शब्दरत्नकारणम् आशयः तस्मात् चेति इति। तस्मादित्युत्तरस्य इति जाग्रति विहितविशेषणसम्भवः शब्दार्थः। तस्मादित्युत्तरस्य इति जाग्रति विहितविशेषण असम्भवश्च शब्दार्थः। यत्र तस्मादित्युत्तरस्य इति सूत्रं जागर्ति तत्र विहितविशेषणं न भवति। सः किम् उपस्थापयति? तस्मादित्युत्तरस्य इति परिभाषा किम् उपस्थापयति? उत्तरस्य परस्य इत्येव उपस्थापयति, न तु विहितविशेषणम् उपस्थापयति। अतः तस्मिन् सूत्रे जागृते पुनः विहितविशेषणं न जागर्ति। अतः तदेव वदति तस्मादित्युत्तरस्य इति जाग्रति। जाग्रति इति कथं प्रयोगः? हाँ, समीचीनं।
शत्रुप्रत्ययान्त सप्तम्यन्तं पदमिदं जाग्रति एवं च तस्माद्युत्तरस्य इति जाग्रति तर्हि कथं तत्र जागृति सति तर्हि कस्मिन् अर्थे सा विभक्ति सति सति सप्तमी सति सप्तमी उच्यते खलु एवं च तस्माद्युत्तरस्य इति जागृति विहित विशेषण असंभवश्च शब्दात् तस्मात् विहित यतो हि तस्मादित्युत्तरस्य पंचमीं श्रुत्वा तस्मादित्युत्तरस्य इति परिभाषा जागर्ति तस्मात् विहित विशेषण असंभवः इति मनोरमा शब्दरत्नकाराणाम् आशयः विशेष प्रयासः अस्ति चेत् शास्त्रकाराणां तत्र विहित विशेषणम् अङ्गीकर्तुं शक्यते सर्वत्र विना प्रयासेन विना यत्नेन तत्र न भवति व्याख्याकृद्भिः तत्र विहितविशेषणं कल्पितं तर्हि भवति न भवति इति सुतरां न परन्तु शिष्टकृतां व्याख्यानम् अपेक्षते शिष्टाः के शिष्टाः के शिष्टकृतां व्याख्यानमेव शरणम् इति उच्यते तर्हि के शिष्टाः तत्र समीचीनं पृषोदरादिनि यथोपदिष्टम् इति सूत्रे भाष्ये भाष्यकाराः शिष्टस्य लक्षणं वदन्ति कुम्भीधान्याः अलोलुपाः अगृह्यमाणकारणाः किञ्चिदन्तरेण कस्यांचित् विद्यायां पारंगताः तत्र भवन्तः शिष्टाः शिष्ट मतलब सब लोग नहीं होते हैं कि कोई व्याख्यान लिख दिए और वो शिष्ट व्याख्यान हुए अगृह्यमाण कारणाः किंचित अंतरेण कस्यांचित् विद्यायां पारंगताः तत्र भवन्तः शिष्टाः एवं च शिष्टकृतां व्याख्यानम् अस्ति चेत् विहितविशेषणम् अङ्गीकर्तुं शक्यते अस्तु अग्रे अग्रे हलिति तस्य च सूतिसीत्येवं रूपत्वम् एकदेशविकृतन्यायेन बोध्यम् हलिति इदानीं हल्याभ्यपरस्य परस्य सूतिसि अपृक्तहलां लोपः अनेन सूत्रेण क्रियते इदानीं सूतिसि इति उच्यते सूतिसि इति उच्यते सूतिसि इति सः हल् कथं भवति सूतिसि सु रूपं हल् कथं भवितुमर्हति तद् इदानीं सूत्रेण किम् उच्यते सूतिसि हल् लुप्यते अपृक्तं हल् लुप्यते सूतिसि इत्यत्र हल् इत्यनेन कथम् अन्वयः कर्तुं शक्यते सुरूपं हल् वक्तुं न शक्यते सुरूपं हल् वक्तुं शक्यते वा तिरूपं हल् वक्तुं शक्यते वा तदेव उच्यते तस्य सूतिसि इत्यत्र तर्हि हल् यदा सु इत्यत्र उकारः लुप्यते तदानीं स भवति सः इदानीम् अपृक्तत्वेन हल् उच्यते खलु तर्हि स इत्यस्य सु इति ज्ञानं कथमस्ति तदेव वदति मनोरमाकारः तस्य सूतिसि इत्येवं रूपत्वम् एकदेशविकृतन्यायेन बोध्यम् तस्य नाम हलः स त स इत्येतेषां हलां सूतिसि इत्येवं रूपं कथं ज्ञायते न एकदेशविकृतन्यायेन एकदेशविकृतम् अनन्यवत् इति काचित् परिभाषां शेखरे प्रथमतन्त्रे अन्तिमे इयं परिभाषा एकदेशविकृतम् अनन्यवत् अर्थात् एकदेशस्य विकृतेपि सः अन्यवत् न भवति इति वचति न अनन्यवत् अन्यवत् न भवति तत्र लौकिकम् एकम् उदाहरणं सम्यक् प्रदर्शितं किं लौकिकम् उदाहरणं छिन्नेपि पुच्छे श्वाश्वेव न चाश्वो न तु गर्धवः इदानीं शुनः छिन्ने पुच्छे छिन्नेपि किं सः श्वा भवति वा गर्धवः भवति वा श्वा एव भवति एवं च छिन्नेपि पुच्छे श्वा एव न तु गर्धवः एवं च अनेन न्यायेन अत्र स त स इत्यतेषां सूतिसि इति रूपम् अवगन्तव्यं भवति इति मनोरमाकारेण उच्यते हलिति तस्य सूतिसि इत्येवं रूपत्वम् एकदेशविकृतन्यायेन बोध्यम् लुप्यते इति यद्यपि तत्र शब्दरत्नकारणम् आशयं वदति
एकदेशविकृतन्यायेनेति स्थानिवत्वस्योपलक्षणमिदम्। इदानीम् एक मनोरमाकारेण तावत् एकदेशविकृतन्यायेन स त स इत्यतेषां सूति सि इत्येवं रूपं कल्पितम् एकदेशविकृतन्यायेन। वस्तुतः अत्र एकदेशविकृतन्यायः न प्रवर्तते इति शब्दरत्नकाराणाम् आशयः। किमर्थं न प्रवर्तते नाम यत्र अर्थं तदधिकं वा विकृतं तत्र जातिव्यञ्जकभूयो अवयवदर्शनाभावेन तावत् एकदेशविकृतन्यायः न प्रवर्तते, तत्र स्थानिवत्वात् कार्यं साधनीयं भवति इति उच्यते। तदेव शब्दरत्नकारः अत्र वदति यत्र जाति इत्युक्ते अर्थं तदधिकं वा विकृतमस्ति। इदानीं शुनि पुच्छे नष्टे कश्चन भागः नष्टः इति कृत्वा तस्य स्वरूपत्व अङ्गीकर्तुं शक्यते। यदि अर्धं शरीरमेव नष्टं मुखं विकृतं तर्हि कदाचित् अवगन्तुं प्रत्यभिज्ञा कदाचित् न जायेत। अर्थं तदधिकं वा अङ्गं यदि नष्टं तदानीं तत्र एकदेशविकृतन्यायेन कार्यं साधयितुं न शक्यते, तत्र स्थानिवत्सूत्रेणैव कार्यं साधनीयम् इति। भूयो अवयवदर्शनाभावेन तत्त्व अप्रतीतौ इति मूले। अतः अत्र शब्दरत्नकारेण किमुच्यते एकदेशविकृतन्यायेन इति यत् मनोरमाकारेण उक्तं तत्तु स्थानिवत्वस्य उपलक्षणम्। उपलक्षणपदेन अत्र अरुचिः एव प्रदर्श्यते, नाम तत्र स्थानिवत् एकदेशविकृतन्यायेन नास्ति, अपि तु स्थानिवत् सूत्रेण तावत् यतोहि तत्र सु इत्यत्र कः लुप्तः उकारः लुप्तः, अतः अर्धाधिकभागः एव लुप्तः, ति इत्यत्र इकारः लुप्तः, अर्धाधिकभागः एव लुप्तः खलु, तर्हि तेन प्रत्यभिज्ञा न जायेत। तस्मात् तत्र एकदेशविकृतन्यायेन इति यत् मनोरमाकारेण उक्तं तत्तु स्थानिवत्वस्य उपलक्षणम्। अतः स्थानिवत्वम् आधारीकृत्य मनसि निधाय तथा तैः उक्तम् इति शब्दरत्नकृता उच्यते। एकदेशविकृतन्यायेन इति स्थानिवत्वस्य उपलक्षणमिदम्। तदेव उच्यते एव, पठतु। अर्धाधिकविकारेण प्रत्यभिज्ञाभावा अवच्छिन्न पुच्छस्वदृष्टान्तमूलकन्यायस्य अत्र अप्राप्तिरिति बोध्यम्। मनोरमाकारेण तु एकदेशविकृतन्यायेन इति उक्तं। शब्दरत्नकृतादौ तावत् तत्र अरुचिं प्रदर्श्य परन्तु अत्र सु इत्यत्र उकारे लुप्तेपि स इत्यत्र सु इति प्रत्यभिज्ञा जायते एव। एवं प्रत्यभिज्ञा तु यत्र सुतरां न ज्ञायते तदर्थं स्थानिवत्वस्य आश्रयणम् आचार्यैः कृतम्। अत्र सु इत्यत्र उकारे लुप्ते आदेशग्रहणेन एकदेशविकृतन्यायः प्रत्याख्यातः अस्ति। आदेशग्रहणेन यत्र कुत्रापि एकदेशविकृतन्यायः आगच्छति तत्र तावत् अनुमानिकस्थान्यादेशः परिकल्पितो भवति इति तात्पर्यम् आश्रित्य यत्र स्थानिवद्भावः उच्यते अनुमानिक विषये तत्र एकदेशविकृतन्यायः कल्पयितव्यः। यदा एकदेशविकृतन्यायः आगच्छति तत्र अनुमानिकस्थान्यादेशः कल्पयितव्यः इति भावः इति धिया एव तावत् आचार्यैः प्रतिपाद्यते। तत्तु अन्या कथा अस्ति, तत्र कदाचित् व्याख्यास्यामः। इदानीं तथा कालः नास्ति। आदेशग्रहणेन प्रत्याख्यातम्। स्थानवदादेशो न विधौ इति सूत्रे आदेशग्रहणेन एकदेशविकृतन्यायः प्रत्याख्यातः। एकदेशविकृतन्यायस्य तावत् आवश्यकता नास्ति इति वदन्ति। एकदेशविकृतन्यायः
नहीं तदानीम् एवं भवति एकदेशविकृतन्यायः मास्तु अर्थात सु इत्यस्य स्थाने सकारः आदेशः तात्पर्यं भवति सु उद्देश्य अजन्नासिक तद् अग्रे आयाति तद् वदति तदा मूले अस्ति एव अस्ति तथा तत् आगमिष्यति तथा क्लिष्टव्याख्यानं कल्पयितुं न शक्यते इति सूतिसीनां हल् लुप्यते इति उच्यते चेत् तथा क्लिष्टव्याख्यानं नाङ्गीक्रियते इति अत्र उच्यते तदेव अवगन्तव्यं चेत् आचार्यैः उच्यते तत् वरमेव एवं च एकदेशविकृतन्यायेन इति यत् मनोरमाकारेण उक्तं तत्र स्थानिवत्वस्य उपलक्षणमिदम् इति उक्त्वा शब्दरत्नकृता तावत् अत्र यतोहि अर्धाधिकभागः अत्र लुप्तः इति कृत्वा तेन न्यायेन कल्पयितुं न शक्यते अतः अत्र स्थानिवत्वेनैव कर्तव्यम् कुत्र लोपः सुत्वधर्मः कुत्र स इत्यत्र आरोप्यते स इति सु इत्यस्य धर्मः सकारे आगच्छति एवमस्ति एवमस्ति यथा रामसु इति अवस्था वर्तते तर्हि एकः नियमः अस्ति सर्वपदादेशाः दाक्षिपुत्रस्य पाणिनेः एकदेशविकारे हि नित्यत्वं नोपपद्यते उपदेशे जनुनासिक इति सूत्रेण किं क्रियते रामसु इति कल्पितस्य स्थाने रामसु इत्यस्य स्थाने रामस इति आरोप्यते रामस इति तावत् आदेशः क्रियते रामसु इत्यस्य स्थाने तदानीं किं भवति रामस इत्यस्याम् अवस्थायां सकारे राम स इत्यत्र पदान्तत्वम् आश्रियते ततोहि विसर्गः तत्र तावत् कर्तव्यः भवति तर्हि अत्र पदान्तत्वधर्मः रामस इत्यत्र आगमिष्यति उपदेशे नासिक इत्यनेन उकारलोपे सति रामस इत्यत्र पदान्तत्वधर्मः आगच्छति तेन सकारस्य रुत्वं जायते पदान्तसकारे सति रुत्वं तदनन्तरं विसर्गः यतोहि कार्यं दृष्ट्वा एव तावत् अस्माकं स्वाभिः स्थानिवद्भावः कल्पयितव्यः अतः पदान्तत्वधर्मः तावत् अत्र आगच्छेत् रुत्वमपि भवेत् तदर्थं तावत् एतादृशी कल्पना वर्तते इदम् अथवा सु इत्यस्य स्थाने इदमपि कर्तुं शक्यते सु उपदेशजन्नासिक इति सूत्रेण रामसु इत्यस्य स्थाने रामस अथवा सु इत्यस्य स्थाने सकारः आदेशः सु इत्यस्य स्थाने सकारः आदेशः तस्य आशयः अयम् अस्ति कः धर्मः तत्र आरोप्यते सु इत्यस्य स्थाने सु इत्यत्र जो हि अनवृत्ति धर्म शुद्धधर्मः शुद्ध प्रत्ययत्वादि धर्माः सन्ति शुद्ध प्रत्ययत्वादि धर्माः सन्ति ते धर्माः गमिष्यन्ति तदेव आरोपः क्रियते खलु स इत्यत्र आरोपः क्रियते खलु तदेव सूतिसि अपृक्तं हल् इत्यत्र हल् सूत्यस्य अवयवत्वं कथम् इति सूत्रम् आगच्छति हलि नाम स त इत्यत्र कथं भावेन सूत्रं निवारितः खलु शङ्का निवारिता खलु निवारिता सत्यं सत्यं स्थानिवद्भावेनैव शङ्का निवारिता स इत्यत्र सुत्वधर्मः आनीयते आरोप्यते स्थानिवत्सूत्रेण स्थानिवद्भावेन स इत्यत्र सुत्वधर्मः शङ्का निवृत्ता सूत्रं यदा आगच्छति तदानीं किं भविष्यति सूत्रम् आगमिष्यति तर्हि सु इत्यस्य अपृक्तं हल् भविष्यति तस्य लोपः प्रसङ्गं तत् नाहं गातिमान् अस्माकम् अपृक्तः एवं च
हल तो धर्म आने तुम न शक्यते अतः सुत्वधर्मः एव स हलन्ते श इत्यत्र सुत्वधर्मः सूत्रीयः सूतीसीयः निर्देशात् स धर्मः अत्र आरोप्यते वक्तुं शक्यते तत् आचार्य उक्तं खलु आदेशग्रहणेन सा परिभाषा किञ्च अत्र अर्धाधिकभागः लुप्तः इति कृत्वा अत्र शब्दरत्नकारेण अरुचिः प्रदर्शिता अतः अनया परिभाषया कथनापेक्षया स्थानिवद्भावेन अत्र इति वक्तुम् उचितम् और अनुमानिक स्थानीय देशः अत्र कोऽपि एक जत् जत् एक देश विकृतं न्यायः उच्यते तत् तत् सर्वत्र अस्माभिः एक अनुमानिक स्थानीयादेशः अनुमानिक स्थानीय यत्र यत्र आगच्छति एक देश विकृतं न्यायः तत् सर्वत्र अनुमानिक एवं तेषां चर्चा अस्तु अस्तु अयं भागः समाप्तः इदानीं लोपः इति प्रसङ्गः अन्यः प्रसङ्गः चिन्ता नास्ति तर्हि अग्रिमे व्याख्याने तावत् पश्यामः अग्रे के विचाराः धन्यवादः